श्रीमन्नारायणीयं दशकं 16 दक्षो विरिञ्च तनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश तदौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिचे त्वदंसे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौगा दैत्यं सहस्रकवचं कवचैपरीतं सहस्रवत्सरतपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरण्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोदते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं व्रजिगायमारम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविसिकैर्विगसद्विलासैः विद्यन्मुहुर्मुहुरकम्बमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गणावो मन्मानसं त्विहजुषत् त्वमिति प्रवानः त्वं विस्मयेन परितस्तुव तामतैषां प्रादर्शयस्व परिचारककातराक्षी सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्तो नात्यातृदस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्द स भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् कृत्तेशमर्दितमकस्तु कृत्तशीर्षो देवप्रसादितहरा ततलब्धजीवः त्वत्पूरितकृतवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटानिक्करै भगवति अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद।